गं గణపతయే నమః. ఓం నమః శివాయ. ఓం జై శ్రీమాత్రే నమః. ఇవాళ మనము శ్రీ లలితా సహస్ర పారాయణములోని 136 నుండి 140 శ్లోకముల వరకు విని నేర్చుకుందాము. Today we will try to hear the shlokas number 136 till 140 from goddess Sri Lalitha Sahasra Parayanam and learn them. Dikshita दैत्यसमनी सर्वलोकवसङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकालापरिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी. ఓం జై శ్రీమాత్రే నమః.